सर्वानिर्नदमे गृहात् कण्ठद्वारान्तराधृषान् नित्यपुष्टाङ्गरीषिणे ईश्वरीगुं सर्वभूतानां तामिहोमह्वयेष्टियं श्रीर्मे भजतु अलक्ष्मीर्मे नश्यतु मनसः काममाकूतिं वाचः सत्यमशीमहि पशूनागुं रूपमन्नस्महि श्रीशयदायितः कर्तमेन प्रजा भूतामयि सम्भवकर्तमायि आवसरदिग्धानि दिक्लीनमतमे गृहे निजदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं भुवर्णां हेममालिनीं सूर्यां हिरण्मये लक्ष्मीं जातवेदो ममावह पद्ममालिनीं चन्द्रां हिरण्मये लक्ष्मीं जातवेदो ममावह भूत्वा जुहुयादाशमन्वहं श्रियः पञ्चदश छन्दः श्रीकामस्तदञ्जवेद आनन्दः कर्तमस्तीव दिक्लीत इति विश्रुताः ऋषयस्ते त्रयः पुत्राः स्वयं श्रीदेवदेवता पद्मानने पद्म ऊरो पद्माक्षी पद्मसम्भवे त्वं महाभजस्व पद्माक्षी येन सौख्यं लभाम्यः अस्मदायुधगोदायी धनदायी महाधने धनं नेरिषतां देवीं सर्वकामार्थसिद्धये पुत्रपौत्रधनं धान्यं हस्तेष्वादाविगोरथं प्रजानां भवन्तं करोतु मा चन्द्राभाण्डक्षां श्रियमीश्वरीं चन्द्रसूर्याग्निसर्वाभां श्रीमहालक्ष्मीमुपास्महे धना भक्तानां श्रीसूक्तञ्जपे सदा परसन्तु देवि पावलिदेवा अभ्रस्य विद्युतः रोहन्तु सर्ववीराण्यवब्रह्मद्विषोजहि पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलागिराक्षी विश्वप्रिये विष्णुमनोनुकूले तत्पादपद्मं महिसन्निधत्स्व यासा पद्मासनस्था विपुलकटितटी पद्मभद्रागिराक्षी गम्भीरावर्तनाभिस्ननभरणमिदास्तोत्तरीया लक्ष्मी दिव्यैर्गजेन्द्रैर्मणिगणखचितैः स्नापिता हेमकुम्भैः नित्यं सा पद्महस्ता मम वसुदुर्गे सर्वमाङ्गल्ययुक्ता लक्ष्मीं श्रीसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं राजीभूतसमस्तदेव वृणां लोकैकदीपान्तरां श्रीमन्नदाक्षरभ्रमब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्य कुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां शुद्धलक्ष्मीर्मोक्षलक्ष्मी जयलक्ष्मी सरस्वती श्रीलक्ष्मीर्वरलक्ष्मीष्टप्रसन्ना मम सर्वदा वराङ्कुशो वाचमभीतिमुद्राङ्करे वहन्ति कमलासनस्ता बालार्ककोटिप्रतिभाङ्गनेत्रां हरेहं वां जगदीश्वरीन्तां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवि नारायण नमोऽस्तुते महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् सातवेदसे सनवामसोममराजीयतोऽनः दिवेदः सनः पुरुषदिरिदुरितानि विश्वानामेव सिद्धं दुरिताः चिन्तिः तामग्निवर्णान्तपसादिवन्तीमैलोचनीकर्मफले दुर्गा देवी गुं शरणमहं प्रपद्ये शतरसे नमः अग्ने त्वं दादयानव्य अस्मात् स्वस्तिभिरति दुर्गानि विश्वाः प्रोष्ठपतिमेव फलान अरुणी भवादोकायतनयाय धैर्योः विश्वादिना दुर्गः जातवेदस्मिन् भण्डनावादिविदादिपरिषि अग्ने अद्रिमन्मनसा गृह्णानो अस्माकं बोध्यविता तनूनाः पुनराजितकुं सहमानमग्रमग्निगुम्भमेव परमार्थस्थादो सनः पुरुषदिति दुर्गानि विश्वाक्षामदेवो अतिदुरितात्यग्निः प्रत्नोषिकमेज्ञाध्वरेषु सनाच होदानव्य नागस्य पृष्ठमभिसंवदानो वैष्णवीं लोकयहमादयन्तां कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गः प्रचोदयात् भूमिर्भूम्ना द्योर्वरिणान्तरिक्षं महित्वा तमपनस्त्वोद्दीपयामसि यत्ते मन्युपरोक्तश्च पृथिवीमनदध्वजे आदित्या विश्वेन देवावदमश्च समदेवी वाचवी ब्रह्मवत्यतः पितॄणां स्तोत्रं चक्षुर्दमनः देवी हिरण्यगर्भिणी देवी प्रसूवरी सदने सत्यायने सीता समुद्रवती सावित्री आनो देवी मह्यङ्गी महोधरणी महोधरिष्ठद शृङ्गे शृङ्गे यज्ञे यज्ञे विभीषणी इन्द्रपत्नी व्यापिनी सरसिरेह वायुमती जलशयनी स्वयंधाराजा सत्यं गोपरिमेधिनी स्वपरिधत्तङ्गाय विष्णुपत्नी महीं देवी माधवी माधवप्रिया लक्ष्मी प्रियसखीं देवी नमाम्यच्युतवल्लभां धनधरायै च विद्महे सर्वसिद्ध्यै च धीमहि तन्नो धनाः प्रचोदयात्
शृण्वन्ति श्रवणाममलस्य गोपा पुण्यामस्यापशनो विवाचम् महीं देवी विष्णुपत्नी मसूर्या प्रदेशे मेनागुं हमिषा गिरामः त्रेधा विष्णुगायो विचक्रमे महीं दिवं पृथिवीमन्तरिक्षं तत्सोनैति स्रव इत्समाना पुण्यकुश्लोकगिरमानाय गृह्णवती अजदेवा गन्धर्वा मनुष्याः पितरोऽसुरास्तेषां सर्व भूतानां माता मेदिनी महता मही सावित्री आनो देवी मह्यङ्गी महोधरणी महोदधिष्ठतो शृङ्गे शृङ्गे यज्ञे यज्ञे विभीषणी अदितिर्देवा गन्धर्वा मनुष्याः पितरोऽसुरास्तेषां सर्वभूतानां भूषितां दुर्भिडां दिग्गभयोधरान्विताः इति वराक्षी नवशालिमञ्जरीं विगन्धधानां शरणं भजामहे सप्तमवृत उणापणन्तो यत्र धीरा मनसा वाचमक्कदा अत्राजघाय सख्यालजानते भद्रेशां लक्ष्मीर्निहिताभिवाची लीलां देवीं शरणमहं प्रपद्ये सोमस्त्रिगतो विष्णुपत्नी विश्वपिताय जयन्ती सुबोधिष्मानो अस्मति दुर्मस्ते विष्णुपत्नी च विद्महे श्रीभूसख्यै च धीमहि तन्नो लीला प्रचोदयात् अर्यमनं बृहस्पतिमिन्द्रं दानाय चोदय वाचं विष्णुगुं सरस्वतीगुं सवितारं च वाजिनं सोमगुं राजानं वर्णमग्निमन्वारभामहे आदित्यां विष्णुगुं हस्ताभ्यागुं सरस्वत्यै वाचो यन्त्रेणाग्नेस्त्वा साम्राज्ये नाभिषिञ्चामीन्द्रस्य बृहस्पतेस्त्वा साम्राज्ये नाभिषिञ्चामि निषदादधृतो व्रणः पश्चास्त्वा साम्राज्याय सुकृतुः देवस्य त्वाद विदुः प्रसवे अश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्यां तेजसे ब्रह्मवर्चसायाभिषिञ्चामि देवस्य त्वाद विदुः प्रसवे अश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्यां सरस्वत्यै भैषज्येन वीर्यायान्नाद्यायाभिषिञ्चामि देवस्य त्वाद विदुः प्रसवे अश्विनोर्बाहुभ्यां पूष्णयेन श्रियङ्गितदेवलायाभिषिञ्चामि यमददाद्रभदं रक्षतं दिवो दासंवध्यस्वाय दाशुषे उदक्षिभ्यो वनीरविन्दो विषमेभ्यो अस्सवो वाजिनीवती प्रणो देवी सरस्वती वाजेभिर्वामस्तव तथैव बृहति विध्वने गृहपस्तुत्यादिगिरिशा सरस्वती सरस्वतीभिरोने शिवस् भद्रं पश्येमाक्षभिरुद्राः श्रीरङ्गैः सृष्टवागुंसस्तनोभिः विषेम देवहितयदायुः स्वस्ति न इन्द्रो वृद्धस्तवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति न बृहस्पतिर्दधातु ॐ शान्तिः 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 ॐ लं ॐ अस्पृतये नमः पृथिव्ये नमः औषधीभ्यः नमो वाचे नमो वाचस्पतये नमो विष्णवे बृहदे करोमि ॐ शान्तिः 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 नमो वाचे याचोदिता याचानिदिता वाचे नमो वाचस्पतये नमः ऋषिभ्यो मन्त्रगुभ्यो मन्त्रपतिभ्यो मामृगय शर्म में जो शर्मा पृथ्वी शर्मा विश्वमिदं जगत् शर्मा चंद्र सूर्य शर्मा ब्रह्म प्रजापति भूतं वदिष्ये भुवनं वदिष्ये तेजो वदिष्ये ईशो वदिष्ये तपो वदिष्ये ब्रह्म वदिष्ये सत्यं वदिष्ये तस्मा अहमिदमुपस्त्रणमुपस् ఒకసారి మీరు లేచి అమ్మవారికి పసుపు ముద్దను పెట్టండి చేతికి మొహానికి అన్నిటికీ కూడా మళ్ళీ పంచామృతాలకు ఒకటి నిదానంగా అభిషేకం చేస్తూ ఉండండి तामहावह जातवेदो लक्ष्मीमणपगामिनी यस्यां हिरण्यं विन्देयङ्गामश्रं पुरुषाणः अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मादेवी च सदा कांसोऽस्मिदां हिरण्यया लक्ष्मीः उभयतुमादेवदः कीर्तिश्चमृणादः प्रादुर्भूतोऽस्मिराष्टेऽस्मिन् कीर्तिमर्थं ददातु मे शुद्धिवासामलक्ष्मीर्नाशयाम्यहम् अभूतमद चतुर्युगं हृदिष्टमे अष्टायुगं हृदिष्टमे द्वायुगं हृष्टमे षट्युगं हृष्टमे चत्वारिगं हृष्टमे चतुश्चत्वारिगं हृष्टमे अष्टाचत्वारिगं हृष्टमे वाजष्टपसवष्टाभिजष्टकदुष्टद्वष्टमूर्धा च विष्णुयष्टान्त्य येनष्टान्त्यष्टभुवनष्टभुवनष्टाधिपतिष्ठः
हिरा देवहोर्मनर्यज्ञनिर्वहस्पतिरुत्थामदानि सगुंसद्विश्वे देवासो उक्तवाचः पृथिवी मातर् मामाहि गुंसीर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुमदिष्यामि मधुमतीं देवेभ्यो माहि गुंसीर्विश्वस्मै प्राणाय बाणाय ज्ञानाय दानाय प्रतिष्ठायै आभिर्गीर्भिर्गिरतोण ऊणमाप्याय हरिवो वर्धमानः यदा स्तोतुभ्यो महिगोत्रादुजासि भूयिष्ठवादो अधदे स्यामः ब्रह्म प्रावासिष्मदन्नो माहासीत् ॐ शान्तिः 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 सन्त्वासिं च मृगशः प्रजामायुर्धनं च ॐ शान्तिः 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 तच्छयोरावृणीमहे गातुयज्ञाय गातुयज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः नमो ब्रह्मणे नमस्ते वायो त्वामेव प्रत्यक्षं ब्रह्म वदिष्यामि आदं वदिष्यामि सत्यं वदिष्यामि तन्मामवदो तद्वक्तारमवदो अवतु माम् अवतु वक्तारम् ॐ शान्तिः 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 वसवस्त्वा पुरस्तादपि शिञ्चन्तु गायत्रेण छन्दसा आदित्याः स्वावस्तादपि शिञ्चतु जागतेन छन्दसा विश्वे त्वा देवा उत्तरतोऽभिषिञ्चन्त्वरे देवाय स्वधाम्ने अषाढाय सहमानाय मेढुषे तिग्मायुधाय भरदाशनोदन त्वादत्तेभिरुद्दशन्तमेभिः शतगुंभिमा अशीयभेषणेभिः यस्मद्वेषो विदलव्यगुंहः विमीरागुष्टादयदानवयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा प्राणानां ग्रन्थिरसि रुद्रमा विशान्तकः तेनान्येन आप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदाशिवो ॐ शान्तिः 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 ముందు బొట్టు నిదానంగా తీసి అందరూ పెట్టుకోమని చిన్న ప్లేట్లో వేయండి. కింద పసుపు మంది కలిసి కదా చిన్న ప్లేట్లో పెట్టు. చిన్న ప్లేట్లో చిన్న ప్లేట్లు వేసి బేషన్ తీసాను. బేషన్ తీసాను. आचरणीयं समर्पयामि नैवेद्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् सत्यं वर्तेन बलिहिञ्चामि अमृतमस्तु बलाय नमः धूपम्